श्री गुरुभ्यो नमः श्री परमगुरुभ्यो नमः श्री परात्परगुरुभ्यो नमः श्री परमेष्ठी गुरुभ्यो नमः श्री सोशाखा गुरुभ्यो नमः श्री काण्वशाखा गुरुभ्यो नमः सर्वेभ्यो गुरुवर्गेभ्यो नमो नमः वन्देऽहं मङ्गलात्मानं भासदुवं वेदविग्रहं याज्ञवल्क्यं मुनिश्रेष्ठं कृष्णं हरिहरप्रभः जितेन्द्रियं जितक्रोधः सदा ध्यानपरायणं आनन्दं निलयं वन्दे योगानन्दमुनिस्परं वेदान्तवेद्यं सकलादवैद्यं दया सुधासिन्धुरनन्तरूपं श्रीयाज्ञवल्क्यं परिपूर्णचन्द्रं श्रीमद्गुरुनित्यमहं नमामि। गणनाथ सरस्वती रविशुक्लो बृहस्पति पञ्चैतानि स्मरं नित्यो वेदवाणी प्रवर्तते वन्दे श्री शारदां देवी विष्माधि पञ्चदेवतः गुरुं च रामचन्द्रं च वासुदेवाभिधानकं वेदशिव शिवो वेदो वेदध्यायि सदाशिव तस्मात् नित्यप्रयोक्तेन वेद एव सदा पठेत् हरेः।